अथ प्रजानामधिप प्रभाते जाया प्रतिग्राहित गंधमाल्यां वनाय पीत प्रतिबद्धवत्सां यशोधनो धेनु मृषेर्मुमोच। अधेति अथ निशापनयनानन्तरं यश एव धनं यस्य स यशोधनः कीर्ति संपन्नः प्रजानामधिपो दिलीपः प्रभाते प्रातःकाले जायया सुदक्षिणया प्रतिग्राहिते स्वीकारिते गंधमाल्ये यया सा जाया प्रतिग्राहित गंधमाल्या ताम पीतं पानमस्यास्तीति पीतः पीतवान इत्यर्थः। अर्श आदित्वाद अच्प्रत्ययः पीता गावो भुक्ता ब्राह्मणा इति महाभाष्य प्रयोग दर्शनात् पीतः प्रतिबद्धः वत्सो यस्यास्ताम् ऋषेर्धेनुं वनाय वनं गन्तुं मुमोच क्रियार्थोपपदे इत्यादिना चतुर्थी जायापद सामर्थ्यात् सुदक्षिणायाः पुत्रजनन योग्यत्वमस्तीति सूचितम् तथा च श्रुतिः पतिर्जायां प्रविशति गर्भो भूत्वा स मातरं तस्यां पुनर्नवो भूत्वा दशमे मासि जायते तज्जाया जाया भवति यदस्यां जायते पुनः इति। यशोधन इत्यनेन पुत्रवत्ता कीर्तिलोभात् राजानर्हेऽपि गोरक्षणे प्रवृत्त इति गम्यते। अस्मिन् सर्गे वृत्तमुपजातिः स्यादिन्द्रवज्रा यदि तौ जगौ गः उपेन्द्रवज्रा जतजास्ततो गौ इत्यत्रोक्तं केदारेण अनन्तरोदीरितलक्ष्मभाजः पादा यदीया उपजातयस्ताः इति। तस्याः खुरन्यास पवित्रपांसुम् अपांसुलानां धुरिकीर्तनीया मार्गं मनुष्येश्वरधर्मपत्नी श्रुतेरिवार्थं स्मृतिरन्वगच्छत्। तस्या इति पांसवो दोषा आसां सन्ति इति पांसुलाः स्वैरिण्यः स्वैरिणी पांसुलेत्यमरः सिद्ध्मादिभ्यश्च इति लच् प्रत्ययः। ता न भवन्तीति अपांसुलाः तासां धुरि अग्रे कीर्तनीया परिगणनीया मनुष्येश्वर धर्मपत्नी दिलीप धर्मपत्नी सुदक्षिणा खुरन्यासैः पवित्र पांसुं तस्यां धेनोः मार्गं स्मृतिः मन्वादिवाक्यं श्रुतेर्वेदवाक्यस्य अर्थमभिधेयमिव अन्वगच्छत् अनुसृतवती यथा स्मृतिः श्रुतिक्षुण्णमेव अर्थमनुसरति तथा सापि गोघुरक्षुण्णमेव मार्गमनुससार इत्यर्थः। धर्मपत्नीति अत्र अश्वखासादिवत् तादध्ये षष्ठीसमासः प्रकृतिविकारभावाभावात्। निवर्त्य राजा दयितां दयालुः तां सौरभेयीं सुरभिर्यशोभिः पयोधरीभूतचतुःसमुद्रां जुगोप गोरूपधरामिवोर्वीम्। निवर्त्येति दयालुः कारुणिकः स्याद्दयालुः कारुणिकः इत्यमरः स्पृहि गृही इत्यादिना आलुच् प्रत्ययः। यशोभिः सुरभिः मनोज्ञः सुरभिस्यान्मनोज्ञेऽपीति विश्वः। राजा दयितां निवर्त्य सौरभेयीं कामधेनुसुतां तां नन्दिनीं धरन्तीति धराः पचाद्यच् पयसां धराः पयोधराः स्तनाः स्त्रीस्तनाब्दौ
पयोधरा विच्यमरः अपयोधराः पयोधराः संपद्यमाना भूताः पयोधरी भूताः अभूत तद्भावे च्विः कुगति प्रादय इति समासः पयोधरी भूताश्चत्वारः समुद्राः यस्यास्ताम् अनेक मन्यपदार्थे इति अनेक पदग्रहण सामर्थ्यात् त्रिपदो बहुव्रीहिः गोरूपस्य धराम् उर्वीम् वसुधामिव वसुधोर्वी वसुंधरा इत्यमरः जुगोप ररक्ष भूरक्षण प्रयत्नेनेव ररक्ष इति भावः उपूरक्षण इति धातोः कर्तरि लिट् धेनुपक्षे पयसा दुग्धेन अधरीभूताश्चत्वारः समुद्राः यस्याः सा तथोक्ताम् दुग्धतिरस्कृतसागरामित्यर्थः व्रताय तेनानुचरेण धेनोः न्यषेधि शेषोऽप्यनुयायि वर्गः न चान्यतस्तस्य शरीररक्षा स्ववीर्यगुप्ता हि मनोः प्रसूतिः व्रतायेति व्रताय धेनोः अनुचरेण न तु जीवनाय इति भावः तेन दिलीपेन शेषोऽपि अवशिष्टोऽपि अनुयायिवर्गः अनुचरसङ्घः न्यषेधि निवर्तितः शेषत्वं सुदक्षिणापेक्षया कथं तर्हि आत्मरक्षणम् इत्यत आह न चेति तस्य दिलीपस्य शरीररक्षा च अन्यतः पुरुषान्तरात् न च हि यस्मात् मनोः प्रसूयत इति प्रसूतिः सन्ततिः स्ववीर्यगुप्ता स्वपराक्रमेण रक्षिता न हि स्वपराक्रमनिर्वाहकस्य परापेक्षेति भावः आस्वादवद्भिः कवलैस्तृणानाम् कण्डूयनैर्दंशनिवारणैश्च अव्याहतैस्वैरगतैः स तस्याः सम्राट् समाराधनतत्परोऽभूत् आस्वादवद्भिरिति सम्राट् मण्डलेश्वरः येनेष्टं राजसूयेन मण्डलस्येश्वरश्च यः शास्ति यश्चाज्ञया राज्ञः स सम्राट् इत्यमरः स राजा आस्वादवद्भिः रसवद्भिः तृणानां कबलैः ग्रासैः कण्डूयनैः दंशानां वनमक्षिकाणां निवारणैश्च दंशस्तु वनमक्षिकेत्यमरः अव्याहतैः अप्रतिहतैः स्वैरगतैः स्वच्छन्दगमनैश्च तस्याः धेन्वाः समाराधनतत्परः शुश्रूषासक्तः अभूत् तदेव परम् प्रधानम् यस्य स तत्परः तत्परे प्रसितासक्तौ इत्यमरः स्थितस्थिताम् उच्चलितः प्रयाताम् निषेदुषीम् आसनबन्धधीरः जलाभिलाषी जलमाददानाम् छायेवताम् भूपतिरन्वगच्छत् स्थित इति भूपतिः दिलीपः ताम् गाम् स्थिताम् सतीम् स्थितस्सन् स्थितिः ऊर्ध्वावस्थानम् प्रयाताम् प्रस्थिताम् सतीम् उच्चलितः प्रस्थितः सन् निषेदुषीम् निषण्णाम् सतीम् उपविष्टामित्यर्थः भाषायाम् सद वस श्रुव इति वसुप्रत्ययः उगितश्च इति नीप् आसनस्य बन्धे उपवेशने धीरः स्थिरः उपविष्टः सन् इत्यर्थः जलम् आददानाम् पिबन्तीम् सतीम् जलाभिलाषी सन् पिबन् इत्यर्थः इत्थम् छायेव अन्वगच्छत् अनुसृतवान् सन्न्यस्तचिह्नामपि राज्यलक्ष्मीम्
तेजो विशेषानुमितां दधानः आसीदनाविष्कृत दानराजिः अन्तर्मदावस्थ इव द्विपेन्द्रः स इति न्यस्तानि परिहृतानि चिह्नानि क्षत्रचामरादीनि यस्याः तां तथा भूतामपि तेजो विशेषेण प्रतिभातिशयेन अनुमितां सर्वथा राजैवायं भवेत् इति अभ्यूहितां राज्यलक्ष्मीं दधानः स राजा अनाविष्कृतदानराजिः बहिरप्रकटितमदरेखः अन्तर्मदावस्था यस्य स तथा भूतः द्विपेन्द्र इव आसीत् अभूत् लता प्रतानोद्ग्रथितैः स केशैः अधिज्य धन्वा विचचारदावम् रक्षापदेशात् मुनिहो मधेनोः वन्यान् विनेष्यन्निव दुष्टसत्त्वान् लतेति लतानां वल्लीनां वल्ली तु व्रततिर्लतेच्चमरः तासां प्रतानैः कुटिलतन्तुभिः उत् उन्नमय्य ग्रथिताः बद्धाः ये केशाः तैरुपलक्षितः इत्थं भूतलक्षण इति तृतीया स राजा अधिज्ञम् आरोपितमौर्वीकम् धनुर्यस्य सः अधिज्ञधन्वा सन् धनुषश्च इति अनङ्गादेशः मुनिहोमधेनोः रक्षापदेशात् संरक्षणव्याजात् वन्यान् वने भवान् दुष्टसत्त्वान् दुष्टजन्तून् द्रव्यासु व्यवसायेषु सत्त्वमस्त्रीतु जन्तुषु इत्यमरः विनेष्यन् शिक्षयन्निव दावं वनं विचचार वने च वनवह्नौ च दवो दाव इहेष्यते इति यादवः वने सञ्चचार इत्यर्थः देशकालाध्वगन्तव्याः कर्मसंज्ञाहि अकर्मणामिति दावस्य कर्मत्वम् विसृष्टेत्यादिभिः षड्भिः श्लोकैः तस्य महामहिमतया द्रुमादयोऽपि राजोपचारं चक्रुदित्याः विसृष्टपार्श्वानुचरस्य तस्य पार्श्वद्रुमाः पाशभृता समस्य उदीरयामासुरिवोन्मदानाम् आलोकशब्दम् वयसाम् विरावैः विसृष्टेति विसृष्टाः पार्श्वानुचराः पार्श्ववर्तिनो जनाः येन तस्य पाशभृता वरुणेन समस्य तुल्यस्य अनेन अनुभावः सूचितः तस्य राज्ञः पार्श्वद्रुमाः उन्मदानाम् उत्कटमदानाम् वयसाम् खगानाम् खगबाल्यादिनोर्वय इत्यमरः विरावैः आलोकशब्दम् आलोकस्य वाचकम् आलोकया इति शब्दमित्यर्थः उदीरयामासुरिव अवदन् इव इति उत्प्रेक्षा मरुत्प्रयुक्ताश्च मरुत्सखाभम् तमर्च्यमारादभिवर्तमानम् अवाकिरन् बाललताः प्रसूनैः आचारलाजैरिव पौरकन्याः मरुदिति मरुत्प्रयुक्ताः वायुना प्रेरिताः बाललताः हारात् समीपे अभिवर्तमानम् हारात् दूरसमीपयोरिच्यमरः मरुतः वायोः सखा मरुत्सखः अग्निः स इव आभातीति मरुत्सखाभम् आतश्योपसर्ग इति कप्रत्ययः तम् अर्च्यम् पूज्यम् तम् दिलीपम् प्रसूनैः पुष्पैः पौरकन्याः पौराश्च ताः कन्याश्च पौरकन्याः आचारार्धैर्लाजैः आचारलाजैरिव अवाकिरन् तस्योपरि
विक्षिप्तवत्यः इत्यर्थः सखाहि सखायम् आगतम् उपचरति इति भावः धनुर्भृतोऽप्यस्य दयार्द्रभावम् आख्यातमन्तःकरणैर्विशङ्कैः विलोकयन्त्यो वपुरा पुरक्ष्णाम् प्रकामविस्तारफलम् हरिण्यः धनुर्भृत इति धनुर्भृतोऽप्यस्य राज्ञः एतेन भयसंभावना दर्शिता तथापि विशङ्कैः निर्भीकैः अन्तःकरणैः कर्तृभिः दयया कृपारसेन आर्द्रः सिक्तः भावः अभिप्रायः यस्य तत् दयार्द्रभावम् तत् आख्यातम् दयार्द्रभावमेतद् इति आख्यातमित्यर्थः भावस्सत्ता स्वभावाभिप्रायचेष्टात्मजन्मसु इति अमरः तथाविधं वपुः विलोकयन्त्यः हरिण्यः अक्ष्णां प्रकामविस्तारस्य अत्यन्तविशालतायाः फलम् आपुः विमलं कलुषीभवच्च चेतः कथयत्येव हितैषिणं रिपुं च इति न्यायेन स्वान्तःकरणवृत्तिप्रामाण्यादेव विस्रब्धं ददृशुः इत्यर्थः स कीचकैर्मारुतपूर्णरन्ध्रैः कूजद्भिरापादितवंशकृत्यम् शुश्रावकुञ्जेषु यशस्वमुच्चैः उद्गीयमानं वनदेवताभिः सैति स दिलीपः मारुतेन वायुना पूर्णानि पूरितानि रन्ध्राणि येषां तैस्तथोक्तैः अत एव कूजद्भिः स्वनद्भिः कीचकैः वेणुविशेषैः वेणवः कीचकास्ते स्युः ये स्वनन्ति अनिलोद्धताः इत्यमरः उच्चैः आपादितं सम्पादितं वंशः सुषिरवाद्यविशेषः वंशादिकं तु सुषिरम् इत्यमरः वंशस्य कृत्यं कार्यं यस्मिन् कर्मणि तद्यथा भवति तथा कुञ्जेषु लतागृहेषु निकुञ्जकुञ्जौ वा क्लीबे लतादिपिहितोदरे इत्यमरः वनदेवताभिः उद्गीयमानम् उच्चैर्गीयमानं स्वं स्वकीयं यशः कीर्तिं शुश्राव श्रुतवान् पृक्तस्तुषारैर्गिरिनिर्झराणाम् अनोकः कम्पितपुष्पगन्धी तमातपक्लान्तमनातपत्रम् आचारपूतं पवनस्सिषेवे पृक्त इति गिरिषु निर्झराणां शैलनदीप्रवाहाणां प्रवाहो निर्झरो झरः इत्यमरः तुषारैः शीकरैः तुषारौ हिमशीकरौ इति शाश्वतः पृक्तः सम्पृक्तः अनोकहानां वृक्षाणाम् आकम्पितानि ईषत्कम्पितानि यानि पुष्पाणि तेषां यो गन्धः सोऽस्यास्ति इति तथोक्तः ईषत्कम्पितपुष्पगन्धवान् एवं शीतमन्दसुरभिः पवनः वायुः अनाथपत्रं व्रतार्थं परिहृतच्छत्रम् अत एव आतपक्लान्तम् आतपेन सूर्यतेजसा क्लान्तं खिन्नम् आचारपूतम् आचारशुद्धं तं दिलीपं शिषेवे आचारपूतत्वात् स राजा जगत्पावनस्यापि पवनस्य सेव्यः आसीत् इति भावः शशामवृष्ट्यापि विनादवाग्निः आसीद्विशेषा फलपुष्पवृद्धिः ऊनं न सत्त्वेष्वधिको बबाधे तस्मिन् वनं गोप्तरिगाहमाने शशामेति
गोप्तरि रक्षके तस्मिन् राज्ञि वनं गाहमाने प्रविशति सति वृष्ट्या विनापि दवाग्निः शशाम शान्तिं प्राप फलानां पुष्पाणां च वृद्धिः विशिष्यत इति विशेषा अतिशयिता आसीत् कर्मार्थे घञ् प्रत्ययः सत्वेषु जन्तुषु मध्ये यतश्च निर्धारणमिति सप्तमी अधिकः प्रबलो व्याघ्राधिः ऊनं दुर्बलं हरिणादिकं न बबाधे न हिनस्ति स्म सञ्चारपूतानि दिगन्तराणि कृत्वा दिनान्ते निलयाय गन्तुं प्रचक्रमे पल्लवरागताम्रा प्रभापतङ्गस्य मुनेश्च धेनुः सञ्चारेति पल्लवस्य रागो वर्णः पल्लवरागः रागोनुरागे मात्सर्ये क्लेशादौ लोहितादिषु इति शाश्वतः स इव ताम्रा पल्लवरागताम्रा पतङ्गस्य सूर्यस्य प्रभा कान्तिः पतङ्गः पक्षिसूर्ययोः इति शाश्वतः मुनेः धेनुश्च दिगन्तराणि दिशाम् अवकाशान् अन्तरमवकाशावधि परिधानान्तर्धिभेदतादध्ये इत्यमरः सञ्चारेण पूतानि शुद्धानि कृत्वा दिनान्ते सायङ्काले निलयाय अस्तमयाय धेनुपक्षे आलयाय च गन्तुं प्रचक्रमे ताम् देवता पित्रतिथिक्रियार्थाम् अन्वग्ययौ मध्यमलोकपालः बभौ च सातेन सतां मतेन श्रद्धेव साक्षात् विधिनोपपन्ना तामिति मध्यमलोकपालः भूपालो दिलीपः देवता पित्रतिथीनां क्रिया यागश्राद्धदानानि ता एव अर्थः प्रयोजनं यस्यास्तां धेनुम् अन्वक् अनुपदं ययौ अन्वगन्वक्षमनुगेनुपदं क्लीबम् अव्ययम् इत्यमरः सतां मतेन सद्भिः सम्मानीयमानेन मतिबुद्धि इत्यादिना वर्तमाने क्तः तस्य च वर्तमाने इति षष्ठी तेन राज्ञा उपपन्ना युक्ता सा धेनुः सतां मतेन अनुष्ठानेन उपपन्ना श्रद्धा आस्तिक्यबुद्धिरिव बभौ स पल्वलोत्तीर्णवराहयूथानि आवासवृक्षोन्मुखबर्हिणानि ययौ मृगाध्यासितशाद्वलानि श्यामायमानानि वनानि पश्यन् स इति स राजा पल्वलेभ्यः अल्पजलाशयेभ्यः उत्तीर्णानि निर्गतानि वराहाणां यूधानि कुलानि येषु तानि बर्हाण्येषां सन्तीति बर्हिणः मयूराः मयूरो बर्हिणो बर्हीत्यमरः फलबर्हाभ्याम् इनच् प्रत्ययो वक्तव्यः इति मत्वर्धीय इनच् प्रत्ययः आवासवृक्षोन्मुखाः बर्हिणाः येषु तानि श्यामायमानानि वराहबर्हिणादिमलिनिम्ना अस्यामानि श्यामानि भवन्तीति श्यामायमानानि लोहितादिडाज्भ्यः क्यश् इति क्यश् प्रत्ययः वाक्यशः इति आत्मनेपदे शानच् मृगैरधिशासिता अधिष्ठिताः शाद्वला येषु तानि शादाः शष्पाण्येषु देशेषु सन्तीति शाद्वलाः शष्पश्यामदेशाः शाद्वलः शादहरिते इत्यमरः शादः कर्दमशष्पयोः इति विश्वः नडशादाद्वलच् इति ड्वलच् प्रत्ययः वनानि पश्यन् ययौ
आपीन भारो द्वहन प्रयत्नात् गृष्टिर्गुरुत्वात् वपुषो नरेन्द्रः उभावलञ्चक्रतुरञ्चिताभ्याम् तपोवनावृत्तिपथम् गताभ्याम्। आपीनेति गृष्टिः सकृत्प्रसूता गौः, सकृत्प्रसूता गौः गृष्टिः इति हलायुधः, नरेन्द्रश्च उभौ यथाक्रमम् आपीनम् ऊधः, ऊधस्तु क्लीबमापीनम् इत्यमरः। आपीनस्य भारोद्वहने प्रयत्नात् प्रयासात् वपुषो गुरुत्वात् आधिक्याच्च अञ्चिताभ्याम् चारुभ्याम् गताभ्याम् गमनाभ्याम् तपोवनादावृत्तेः पन्थास्तम् तपोवनावृत्तिपथम्। ऋक्पूरब्धूरित्यादिना समासान्तो अप्रत्ययः, अलञ्चक्रतुः भूषितवन्तौ। वसिष्ठधेनोरनुयायिनम् तम् आवर्तमानम् वनितावनान्तात् पपौ निमेषालसपक्ष्मपङ्क्तिः उपोषिताभ्यामिव लोचनाभ्याम्। वसिष्ठेति वसिष्ठधेनोः नन्दिन्याः अनुयायिनम् अनुचरम् वनान्तात् आवर्तमानम् प्रत्यागच्छन्तम् तम् दिलीपम् वनिता जनिताच्यन्तानुरागा सुदक्षिणा वनिता जनिताच्यन्तानुरागायाम् च योषिति इत्यमरः। निमेषेषु हलसा मन्दा पक्ष्मणाम् पङ्क्तिर्यस्याः सा निमेषरहिता सती इत्यर्थः। लोचनाभ्याम् उपोषिताभ्यामिव उपवासो भोजननिवृत्तिः, तम् कृतवद्भ्यामिव वसतेः कर्तरिक्तः पपौ। यथा उपोषितो अतितृष्णया जलमधिकम् पिबति तद्वद् अतितृष्णया सा सुदक्षिणा दिलीपमधिकम् जलोकयद् इत्यर्थः। पुरस्कृता वर्त्मनि पार्थिवेन प्रत्युद्गता पार्थिवधर्मपत्न्या तदन्तरे सा विरराजधेनुः दिनक्षपा मध्यगते वसन्ध्या। पुरस्कृतेति वर्त्मनि मार्गे पार्थिवेन पृथिव्या ईश्वरेण दिलीपेन तस्येश्वर इति अञ् प्रत्ययः। पुरस्कृता अग्रतः कृता धर्मस्य पत्नी धर्मपत्नी धर्मार्धपत्नी चर्थः। अश्वघासादिवत् तादध्ये षष्ठी समासः। तया पार्थिवस्य धर्मपत्न्या प्रच्युद्गता अभिमुखीकृता सा धेनुः तदन्तरे तयोर्दम्पत्योर्मध्ये दिनक्षपयोर्दिनरात्र्योः मध्यगता सन्ध्येव विरराजा। पूर्वार्धेनैव तदन्तर्वर्तित्वे सिद्धे पुनः तदन्तर इति ग्रहणम् अत्र उपमेयोपमानयोः क्रमावस्थानमात्रसादृश्यविवक्षार्थम् इति मन्तव्यम्। अलम् महीपाल तव श्रमेण प्रयुक् तमप्यस्त्रमितो वृथा स्यात् न पादपोन्मूलनशक्तिरंहः शिलोच्चये मूर्च्छति मारुतस्य। अलमिति हे महीपाल तव श्रमेण अलम् साध्याभावात् श्रमो न कर्तव्य इत्यर्थः। अलम् भूषणपर्याप्तिशक्तिवारणवाचकमित्यमरः। अत्र गम्यमानसाधनक्रियापेक्षया श्रमस्य करणत्वात् तृतीया। इतोऽस्मिन् मयि सार्वविभक्तिकस्तसिः प्रयुक्तमपि अस्त्रम् वृथा स्यात् तथा हि पादपोन्मूलने शक्तिर्यस्य तत्तथोक्तम् मारुतस्य रंहः वेगः शिलोच्चये पर्वते
न मूर्छति न प्रसरति। कैलासगौरं वृषमारुरुक्षोः पादार्पणानुग्रहपूतपृष्ठम् अवेहि मां किङ्करमष्टमूर्तेः कुम्भोदरं नाम निकुम्भमित्रम्। कैलासेति कैलास इव गौरं शुभ्रं वृषम् आरुरुक्षोः आरोढुमिच्छोः चामीकरं च शुभ्रं च गौरमाहुर्मनीषिणः इति शाश्वतः। अष्टौ मूर्तयो यस्य तस्य अष्टमूर्तेः शिवस्य पादार्पणं पादन्यासः तदेव अनुग्रहः प्रसादः। तेन पूतं पृष्ठं यस्य तं तथोक्तं शिवः स्वस्योपरि पादं निक्षिप्य वृषम् आरोहतीति भावः। निकुम्भमित्रं निकुम्भसदृशं कुम्भोदरं नाम किङ्करं मां अवेहि विद्धि। पृथिवी सलिलं तेजो वायुराकाशमेव च सूर्या चन्द्रमसौ सोमयाजी च इत्यष्टमूर्तयः इति यादवः। अमुं पुरः पश्यसि देवदारुं पुत्रीकृतोऽसौ वृषभध्वजेन यो हेमकुम्भस्तन निःसृतानां स्कन्दस्य मातुः पयसां रसज्ञः। अमुमिति पुरः अग्रतः स्थितम् अमुं देवदारुं पश्यसीति काकुः। असौ देवदारुः वृषभः ध्वजे यस्य तेन शिवेन पुत्रीकृतः पुत्रत्वेन स्वीकृतः अभूत तद्भावे च्विः। यो देवदारुः स्कन्दस्य मातुः गौर्याः हेम्नः कुम्भ एव स्तनः तस्मात् निःसृतानां पयसाम् अम्बूनां रसज्ञः स्वादज्ञः। स्कन्दपक्षे हेमकुम्भ इव स्तन इति विग्रहः। पयसां क्षीराणां पयः क्षीरं पयोऽम्बुच इत्यमरः। स्कन्दसमानप्रेमास्पदमिति भावः। कण्डूयमानेन कटं कदाचित् वन्यद्विपेनोन्मथितात्वगस्य अथैनमद्रेस्तनया शुशोच सेनान्यमालीढमिवासुरास्त्रैः। कण्डूयमानेनेति कदाचित् कटं कपोलं कण्डूयमानेन कर्षता कण्ड्वादिभ्यो यक् इति यक् ततश्यानच् वन्यद्विपेन अस्य देवदारोः त्वक् उन्मथिता अथ अद्रेः तनया गौरी असुरास्त्रैः आलीढं क्षतं सेनां नयतीति सेनानीः स्कन्दः पार्वतीनन्दनस्कन्दस्सेनानीरग्निभूर्गुहः इत्यमरः। सत्सूद्विषेत्यादिना क्विप् तमिव एनं देवदारुं शिशोच। तदा प्रभृत्येव वनद्विपानां त्रासार्थमस्मिन्नहमद्रिकुक्षौ व्यापारितशूलभृता विधाय सिंहत्वमङ्कागतसत्त्ववृत्ति। तदेति तत्कालः प्रभृतिः आदिः यस्मिन् कर्मणि तद्यथा भवति तथा तदा प्रभृत्येव वनद्विपानां त्रासार्थं भयार्थं शूलभूता शिवेन अंकं समीपं आगताः प्राप्ताः सत्त्वाः प्राणिनः वृत्तिः आहारः यस्मिन् तत् अंकसमीप उत्संगे चिह्ने स्थानापराधयोरिति केशवः। सिंहत्वं विधाय
अस्मिन् अद्रिकुच्छौ गुहायाम् अहम् व्यापारितो नियुक्तः। तस्यालमेषा क्षुधितस्य तृप्त्यै प्रदिष्टकाला परमेश्वरेण उपस्थिता शोणितपारणा मे सुरद्विषश्चान्द्रमसी सुधेव। तस्येति परमेश्वरेण प्रदिष्टो निर्दिष्टः कालो भोजनवेला यस्या सा उपस्थिता प्राप्ता एषा गोरूपा शोणितपारणा रुधिरस्य व्रतान्तभोजनम् सुरद्विषः राहोः चन्द्रमस इयं चान्द्रमसी सुधेव क्षुधितस्य बुभुक्षितस्य तस्य अङ्कागतसत्त्ववृत्तेः मे तृप्त्यै अलं पर्याप्ता नमस्वस्ति इत्यादिना चतुर्थी। सत्त्वं निवर्तस्व विहाय लज्जां गुरोर्भवान् दर्शितशिष्यभक्तिः शस्त्रेण रक्ष्यं यदशक्यरक्षं न तद्यशस्त्रभृतां क्षिणोति। स इति सः एवमुपायशून्यः त्वं लज्जां विहाय निवर्तस्व भवान् गुरोः दर्शिता प्रकाशिता शिष्यस्य कर्तव्या भक्तिः येन स तथोक्तः। ननु गुरुधनं विनाश्य कथं तत्समीपं गच्छेयम् इत्यत आह। शस्त्रेणेति यद्रक्ष्यं धनं शस्त्रेण आयुधेन शस्त्रमायुधलोहयोरिति अमरः। अशक्या रक्षा यस्य तदशक्यरक्ष्यं रक्षितुमशक्यमित्यर्थः। तद्रक्ष्यं नष्टमपि शस्त्रभृतां यशः न क्षिणोति न हिनस्ति अशक्यार्थेषु अप्रतिविधानं न दोषाय इति भावः। इति प्रगल्भं पुरुषाधिराजः मृगाधिराजस्य वचो निशम्य प्रत्याहतास्त्रो गिरिशप्रभावात् आत्मन्यवज्ञां शिथिलीचकार। इति पुरुषाधिराजः पुरुषाणामधिराजो नृपः। इति इत्थं प्रगल्भं प्रौढं मृगाधिराजस्य मृगनायकस्य सिंहस्य वचः निशम्य श्रुत्वा गिरिशस्य ईश्वरस्य प्रभावात् प्रत्याहतास्त्रः कुण्ठितास्त्रः सन् आत्मनि विषये अवज्ञाम् अवमानम् रीढावमाननावज्ञावहेलनम् अशूर्च्छणम् इत्यमरः। शिथिलीचकारा तत्याज इत्यर्थः। अवज्ञातोऽहमिति निर्वेदं न प्राप इत्यर्थः। समानेषु हि क्षत्रियाणामभिमानः न सर्वेश्वरं प्रति इति भावः। प्रत्यब्रवीच्चैनमिषु प्रयोगे तत्पूर्वभङ्गे वितथ प्रयत्नः जडीकृतस्त्र्यम्बकवीक्षणेन वज्रं मुमुक्षन्निव वज्रपाणिः। प्रत्यब्रवीदिति स एव पूर्वः प्रथमः भङ्गः प्रतिबन्धः यस्य स तत्पूर्वभङ्गः तस्मिन् इषुप्रयोगे बाणप्रयोगे पत्रीरोप इषुर्द्वयोरित्यमरः। वितथप्रयत्नः व्यर्थप्रयासः। अत एव वज्रं मुमुक्षन् मोक्तुमिच्छन् त्र्यम्बकवीक्षणेन त्रीणि अम्बकानि लोचनानि यस्य स त्र्यम्बको हरः। दृग्दृष्टिनेत्रलोचनचक्षुः नयनाम्बकेक्षणाक्षीणीति हलायुधः। तस्य वीक्षणेन जडीकृतः निष्पन्दीकृतः स्तम्भित इति यावत् वज्रपाणिरिन्द्रः
वज्रं पाणौ यस्येति विग्रहः प्रहरणार्थेभ्यः परे निष्ठासप्तम्यौ भवतः इति वक्तव्यमिति पाणिशब्दस्य उत्तरनिपातः स इव स्थितः नृपः एनं सिंहं प्रत्यब्रवीत् बाहुं सवज्रं शक्रस्य क्रुद्धस्य अस्तम्भयत् प्रभुः इति महाभारते समृद्धचेष्टस्य मृगेन्द्रकामं हास्यं वचः तद्यदहं विवक्षुः अन्तर्गतं प्राणभृतां हि वेद सर्वं भवान् भावमतोऽभिधास्ये समृद्धेति हे मृगेन्द्र समृद्धचेष्टस्य प्रतिबद्धव्यापारस्य मम तद्वचः कामं हास्यं परिहसनीयं यद्वचः सत्वं मदीयेन शरीरवृत्तिम् इत्यादिकम् अहं विवक्षुः वक्तुमिच्छुः अस्मि तर्हि तूष्णीं स्थीयतामित्याशङ्क्य ईश्वरकिङ्करत्वात् सर्वज्ञं त्वां प्रति न हास्यमित्याह अन्तरिति हि यस्मात् कारणात् भवान् प्राणभृताम् अन्तर्गतं हृद्गतं वाग्वृत्या बहिरप्रकाशितमेव सर्वं भावं वेद वेत्ति विदो लटो वेति नलादेशः भवान् योगेन प्रथमपुरुषप्रयोगः अतः अभिधास्ये वक्ष्यामि वच इति प्रकृतं कर्म सम्बध्यते अन्ये तु ईदृग्वचनमाकर्ण्य असंभावितार्थमेतद् इति अपहसन्ति अतस्तत्र मौनमेव भूषणं त्वं तु वाङ्मनसयोरप्येकविध एव अयमिति जानासि अतो अभिधास्ये यद्वचोऽहं विवक्षुः अस्मि तद् इत्यर्थः मान्यः स मे स्थावरजङ्गमानां सर्गस्थितिप्रत्यवहारहेतुः गुरोरपीदं धनमाहिताज्ञेः नश्यत्पुरस्तादनुपेक्षणीयम् मान्य इति स्थावराणां तरुशैलादीनां जङ्गमानां मनुष्यादीनां च सर्गस्थितिप्रत्यवहारहेतुः सर्गः सृष्टिः स्थितिः पालनं प्रत्यवहारः प्रलयः तेषां हेतुः स ईश्वरः मे मान्यः पूज्यः अलङ्घ्यशासन इत्यर्थः शासनं च सिंहत्वमङ्कागतसत्त्ववृत्ति इत्यादि उक्तरूपं तर्हि विसृज्य गम्यतामिच्यत आह गुरोरिति पुरस्तादग्रे नश्यदिदम् आहिताग्नेः गुरोः धनं गोरूपम् अनुपेक्षणीयम् आहिताग्नेरिति विशेषणेन अनुपेक्षाकारणं हविस्साधनत्वं च सूचयति सत्वं मदीयेन शरीरवृत्तिं देहेन निर्वर्तयितुं प्रसीद दिनावसानोत्सुकबालवत्सा विसृज्यतां धेनुरियं महर्षेः स इति सः अङ्कागतसत्त्ववृत्तिः त्वं मदीयेन देहेन शरीरवृत्तिं जीवनं निर्वर्तयितुं प्रसीद दिनावसाने सायंकाले उत्सुको मम माता आगमिष्यतीति उत्कण्ठितः बालवत्सो यस्याः सा महर्षेरियं धेनुः विसृज्यताम् अथान्धकारं गिरिगह्वराणां दंष्ट्रामयूखैः शकलानि कुर्वन् भूयस्स भूतेश्वरपार्श्ववर्ती किञ्चिद्विहस्यार्थपतिं बभाषे अथेति अथ भूतेश्वरपार्श्ववर्ती
अनुचरः स सिंहः गिरेः गह्वराणां गुहानां देवघात बिले गुहा गह्वरमित्यमरः अंधकारं ध्वान्तं दंष्ट्रयोः मयूखैः कांतिभिः शकलानि खंडानि कुर्वन् निरस्यन्नित्यर्थः किञ्चित् विहस्य अर्धपतिं रूपं भूयः बभाषे हासकारणं अल्पस्य हेतोर् बहुहातुमिच्छन्नित्यादिकं वक्षमाणं द्रष्टव्यम्। एकातपत्रं जगतः प्रभुत्वं नवं वयः कांतमिदं वपुश्च अल्पस्य हेतोर् बहुहातुमिच्छन् विचारमूढः प्रतिभासि मे त्वम्। एकातपत्रमिति एकातपत्रम् एकच्छत्रं जगतः प्रभुत्वं स्वामित्वं नवं वयः यौवनम् इदं कांतं रमणीयं वपुश्च इति एवं बहु अल्पस्य हेतोः अल्पकारणेन अल्पफलाय इत्यर्थः। षष्ठी हेतुप्रयोगे इति षष्ठी हातुं चक्तुं इच्छन् त्वं मे विचारे कार्याकार्य परामर्शे मूढः मन्दः प्रतिभासि। भूतानुकंपा तव चेदियं गौः एका भवेत् स्वस्तिमती त्वदन्ते जीवन् पुनः शश्वदुपप्लवेभ्यः प्रजाः प्रजानाथ पितेव पासि। भूतेति तव भूतेषु अनुकंपा कृपा चेत् कृपा दयानुकंपा स्यादित्यमरः कृपैव वर्तते चेत् इत्यर्थः। त्वदन्ते तव नाशे सति इयमेका गौः स्वस्तिक्षेममस्याः अस्ति इति स्वस्तिमती भवेत् जीवेत् इत्यर्थः। स्वस्त्यासीः क्षेमपुण्यादौ इति अमरः। हे प्रजानाथ जीवन् पुनः पितेव प्रजाः उपप्लवेभ्यो विपद्भ्यः शश्वत् सदा पुनः सदार्धयोः शश्वदित्यमरः पासि रक्षसि स्वप्राणव्ययेन एकधेनुरक्षणाद्वरं जीवितेनैव शश्वद् अखिलजगत्राणमित्यर्थः। अथैकधेनोरपराधचण्डात् गुरोः कृशानुप्रतिमाद्बिभेषि शक्योऽस्य मन्युर्भवता विनेतुं गाः कोटिशः स्पर्शयता घटोध्नीः। अथेति अथ पक्षान्तरे अथवा एकाधेनुर्यस्य तस्मात् अयं कोपकारणोपन्यास इति विज्ञेयम्। अत एव अपराधे गवोपेक्षालक्षणे सति चण्डाद् अतिकोपनात् चण्डस्तु अत्यन्तकोपन इत्यमरः। अत एव कृशानुः प्रतिमा उपमा यस्य तस्माद् अग्निकल्पात् गुरोः बिभेषि इति काकुः भीत्रार्थानां भयहेतुरित्यपादानात् पञ्चमी। अल्पवित्तस्य धनहानिः अतिदुस्सहा इति भावः। अस्य गुरोः मन्युः क्रोधः मन्युर्दैन्ये क्रतौ कृथीत्यमरः। घटा इव ऊधांसि यासां ताः घटोध्नीः ऊधसो अनङ् इति अनङ्गादेशः। बहुव्रीहेरूधसो ग्नीष् इति ग्नीष् ऊधस्तु क्लीबमापीनमित्यमरः। कोटिशः गाः स्पर्शयता प्रतिपादयता विश्राणनं वितरणं स्पर्शनं प्रतिपादनमित्यमरः। भवता विनेतुं परिहर्तुं शक्यः। तद्रक्ष कल्याणपरम्पराणां
भोक्तारमूर्जस्वलमात्मदेहं महीतलस्पर्शनमात्र भिन्नं रुद्धं हि राज्यं पदमैन्द्रमाहुः। तदिति तत्तस्मात् कारणात् कल्याणपरम्पराणां भोक्तारं कर्मणि षष्ठी ऊर्जो बलमस्यास्तीति ऊर्जस्वलम् ज्योत्स्ना तमिश्रेत्यादिना वलच् प्रत्ययान्तो निपातः। आत्मदेहं रक्ष ननु गामुपेक्ष्य आत्मदेहरक्षणे स्वर्गहानि स्यादित्यत आह। महीतलेति ऋद्धं समृद्धं राज्यं महीतलस्पर्शनमात्रेण भूतलसम्बन्धमात्रेण भिन्नं ऐन्द्रं इन्द्रसम्बन्धी पदं स्थानं आहुः स्वर्गात् न भिद्यते इत्यर्थः। एतावदुक्त्वा विरते मृगेन्द्रे प्रतिस्वनेनास्य गुहागतेन शिलोच्चयोऽपि क्षितिपालमुच्चैः प्रीत्या तमेवार्थमभाषतेव। एतावदिति मृगेन्द्रे सिंहे एतावदुक्त्वा विरते गुहागतेन अस्य सिंहस्य प्रतिस्वनेन शिलोच्चयः शैलोऽपि प्रीत्या क्षितिपालं तमेव अर्धम् उच्चैः अभाषतेव इति उत्प्रेक्षा। भाषिदित्ययं ब्रूञिधातोः समानार्थकत्वाद्विकर्मकः। ब्रूञिधातुस्तु द्विकर्मकेषु पठितः। तदुक्तं दुह्याचिपच्दण्डरुधिप्रच्छिचिब्रूयिशासुजिमथ्मुषां कर्मयुक् स्यादकथितं तथा स्यात् निहृकृष्वहाम् इति। निशम्य देवानुचरस्य वाचं मनुष्यदेवः पुनरप्युवाच धेन्वा तदध्यासितकातराक्ष्या निरीक्ष्यमाणः सुतरां दयालुः। निशम्येति देवानुचरस्य ईश्वरकिङ्करस्य सिंहस्य वाचं निशम्य मनुष्यदेवो राजा पुनरप्युवाच किं भूतः सन् तेन सिंहेन यदध्यासितम् आक्रमणं नपुंसके भावेक्तः तेन कातरे अक्षिणी यस्यास्तया बहुव्रीहौ सच्चक्ष्णोः स्वाङ्गात् षच् इति षच् षिद्गौराधिभ्यश्च इति ग्नीष् किं वा वक्ष्यति इति भीत्या एवं स्थितया इत्यर्थः। धेन्वा निरीक्ष्यमाणः अत एव सुतरां दयालुः सन् सुतरामित्यत्र द्विवचनविभज्येत्यादिना सुशब्दात्तरप् किमेत्तिङव्ययेत्यादिना आम् प्रत्ययः। तद्धितश्चासर्वविभक्तिरिति अव्ययसंज्ञा। क्षतात् किलत्रायत इत्युदग्रः क्षत्रस्य शब्दो भुवनेषु रूढः राज्येन किं तद्विपरीतवृत्तेः प्राणैरुपक्रोशमलीमसैर्वा। क्षणुहिंसायामिति धातोः सम्पदादित्वात् क्विपि गमादीनामिति वक्तव्यादनुनासिकलोपे तुगागमे सति क्षदिति रूपं सिद्धम्। क्षतो नाशात् त्रायत इति क्षत्रः। सुबीति योगविभागात् कप्रत्ययः। तामेतां व्युत्पत्तिं कविरर्थतो अनुक्रामति क्षतादित्यादिना। उदग्रः उन्नतः क्षत्रस्य क्षत्रवर्णस्य शब्दो वाचकः क्षत्रशब्द इत्यर्थः। सोऽयं क्षतात् त्रायत इति व्युत्पत्त्या भुवनेषु रूढः किल प्रसिद्धः खलु। नाश्वकर्णादिवत् केवलरूढः किन्तु पङ्कजादिवद्
योगरूढ़ इत्यर्थः। अतः किम् इत्यत आह तस्य क्षत्रशब्दस्य विपरीतवृत्तेः विरुद्धव्यापारस्य क्षतात् त्राणमकुर्वतः पुंसः राज्येन किम् उपक्रोशमलीमसैः निन्दामलिनैः उपक्रोशो जुगुप्सा च कुत्सा निन्दा च गर्हणे इत्यमरः। ज्योत्स्ना तमिस्रे इत्यादिना मलीमसशब्दो निपातितः। मलीमसं तु मलिनं कच्चरं मलदूषितमित्यमरः। तैः प्राणैर्वाकिं निन्दितस्य सर्वं व्यर्थमित्यर्थः। एतेन एकातपत्रमित्यादि श्लोकद्वयोक्तं दत्तोत्तरमिति वेदितव्यम्। कथं नु शक्यो नुनयो महर्षेः विश्राणनाच्चान्यपयस्विनीनाम् इमाम् अनूनाम् सुरभेरवेहि रुद्रौजसा तु प्रहृतम् त्वया स्याम्। कथमिति अनुनयः क्रोधापनयः चकारो वाकारार्थः। महर्षेरनुनयो वा अन्यासाम् पयस्विनीनां दोग्ध्रीणां गवां विश्राणनात् दानात् विश्राणनं वितरणं स्पर्शनं प्रतिपादनमित्यमरः। कथं शक्यः न शक्य इत्यर्थः। अत्र हेतुमाह इमां गां सुरभेः कामधेनोः पञ्चमी विभक्त इति पञ्चमी अनूनां अन्यूनां अवेहि तर्हि कथं परिभवो अस्याः इत्यत्राह रुद्रेति अस्यां गवि त्वया कर्त्रा प्रहृतं तु प्रहारस्तु नपुंसके भावेक्तः रुद्रौजसा ईश्वरसामर्थ्येन न तु तव इत्यर्थः। सप्तम्यधिकरणे च इति सप्तमी। सेयं स्वदेहार्पणनिष्क्रयेण न्याय्यां मया मोचयितुं भवत्तः न पारणा स्यात् विहता तवैवं भवेदलुप्तश्च मुनेः क्रियार्थः। सेयमिति सेयं गौः मया निष्क्रियते प्रत्याह्रियते अनेन परिगृहीतमिति निष्क्रयः। प्रतिशीर्षकम् एरच् इति अच् प्रत्ययः। स्वदेहार्पणमेव निष्क्रयः। तेन भवत्तः त्वत्तः पञ्चम्यास्तसिल् मोचयितुं न्यायादनपेता युक्ता इत्यर्थः। धर्मपथ्यर्थेत्यादिना यत्प्रत्ययः। एवं सति तव पारणा भोजनं विहता न स्यात् मुनेः क्रियाहोमादिः स एवार्थः प्रयोजनम् स च अलुप्तो भवेत् स्वप्राणात्ययेनापि स्वामिगुरुधनं संरक्ष्यमिति भावः। भवानपीदं परवानवैति महान् हि यत्नस्तव देवदारौ स्थातुं नियोक्तुर्न हि शक्यमग्रे विनाश्य रक्ष्यं स्वयमक्षतेन। भवानिति परवान् स्वामिपरतन्त्रः भवानपि इदं वक्ष्यमाणम् अवैति वेत्ति शेषे प्रथम इति प्रथमपुरुषः। भवता अनुभूयते एव इत्यर्थः। कथमित्यत्राह हि यस्मात् कारणात् हि हेतावधारणे इत्यमरः। तव देवदारौ विषये महान् अधिकः यत्नः महता प्रयत्नेन रक्ष्यते इत्यर्थः। इदं शब्दोक्तम् अर्थं दर्शयति। स्थातुमिति रक्ष्यं वस्तु विनाश्य नाशं गमयित्वा स्वयं अक्षतेन अव्रणेन नियुक्तेन इति शेषः।
नियोक्तुः स्वामिनः अग्रे स्थातुं न शक्यं सर्वथा रक्ष्यं वस्तु धेनुरूपं अविनाश्यमेव इति भावः। किमप्यहिंस्यस्तव चेन्मतोऽहं यशःशरीरे भव मे दयालुः एकान्तविध्वंसिषु मद्विधानां पिण्डेष्वनास्था खलु भौतिकेषु। किमिति किमपि किं वा अहं तव अहिंस्यः अवध्यो मतश्चेत् तर्हि मे यश एव शरीरं तस्मिन् दयालुर्भव। ननु मुख्यमुपेक्ष्य अमुख्य शरीरे कोभिनिवेश इत्यत्राह एकान्तेति मद्विधानां मादृशानां विवेकिनां एकान्तविध्वंसिषु अवश्य विनाशिषु भौतिकेषु पृथिव्यादिभूतविकारेषु पिण्डेषु शरीरेषु अनास्था अनपेक्षा खलु आस्था तु आलम्बनास्थानयत्नापेक्षासु कथ्यते इति विश्वः। सम्बन्धमाभाषणपूर्वमाहुः वृत्तस्सनौ सङ्गतयोर्वनान्ते तद्भूतनाथानुग नार्हसि त्वं सम्बन्धिनो मे प्रणयं विहन्तुम्। सम्बन्धमिति सम्बन्धं सख्यम् आभाषणम् आलापः पूर्वं कारणं यस्य तं आहुः स्याद् आभाषणमालापः इत्यमरः सः तादृक् सम्बन्धः वनान्ते सङ्गतयोः नौ आवयोः वृत्तः जातः तत् ततः हे भूतनाथानुग शिवानुचर एतेन तस्य महत्त्वं सूचयति अत एव सम्बन्धिनः मित्रस्य मे प्रणयं याज्ञां प्रणयस्यात् परिचये याज्ञायां सौहृदेऽपि च इति यादवः। प्रणयास्त्वमी विस्रम्भ याज्ञा प्रेमाणः इति अमरश्च विहन्तुं नार्हसि। तथेति गां मुक्तवते दिलीपः सद्यः प्रतिष्ठम्भ विमुक्तबाहुः सन्न्यस्त शस्त्रो हरये स्वदेहं उपानयत् पिण्डमिवामिषस्य। तथेति तथेति गां मुक्तवते त्यक्तवते हरये सिंहाय कपौ सिंहे सुवर्णे च वर्णे विष्णौ हरिं विदुः इति शाश्वतः सद्यः तत्क्षणे प्रतिष्ठम्भात् निर्बन्धात् विमुक्त बाहुः मुक्तहस्तः दिलीपः सन्न्यस्तशस्त्रः त्यक्तायुधः सन् स्वदेहम् आमिषस्य मांसस्य पललं क्रव्यमामिषम् इत्यमरः पिण्डं कबलमिव उपानयत् समर्पितवान् एतेन निर्ममत्वमुक्तम्। तस्मिन् क्षणे पालयितुः प्रजानाम् उत्पश्यतः सिंहनिपातमुग्रम् अवाङ्मुखस्योपरि पुष्पवृष्टिः पपात विद्याधरहस्तमुक्ता। तस्मिन्निति तस्मिन् क्षणे उग्रं सिंहनिपातम् उत्पश्यतः उत्प्रेक्षमाणस्य तर्कयत इत्यर्थः। अवाङ्मुखस्य अधोमुखस्य स्यादवाङ्गप्यधोमुखः इत्यमरः प्रजानां पालयितुः राज्ञः उपरि उपरिष्टात् उपर्युपरिष्टाद् इति निपातः विद्याधराणां देवताविशेषाणां हस्तैः मुक्ता पुष्पवृष्टिः पपात। उत्तिष्ठवत्सेत्यमृतायमानम् वचो निशम्योत्थितमुत्थितः सन् ददर्श राजा जननीमिव स्वां गामग्रतः
प्रस्रविणीं नसिंहम्। उत्तिष्ठेति राजा दिलीपः अमृतवदाचरतीति अमृतायमानं तत् उपमानादाचारे इति क्यच् ततस्यानच् उत्थितम् उत्पन्नं हे वत्स उत्तिष्ठ इति वचो निशम्य श्रुत्वा उत्थितः सन् अग्रतः अग्रे प्रस्रवः क्षीरस्रावो अस्यास्तीति प्रस्रविणी ताम गाम स्वाम जननीमिव ददर्श सिंहं तु न ददर्श। तं विस्मितं धेनुर्वाच साधो मायां मयोद्भाव्य परीक्षितोऽसि ऋषिप्रभावान् मयिनान्तकोऽपि प्रभुः प्रहर्तुं किमुतान्यहिंस्राः। तमिति विस्मितं आश्चर्यगतं कर्तरितः तं दिलीपं धेनुरुवाच किमित्यत्राह हे साधो मया मायां उद्भाव्य कल्पयित्वा परीक्षितोऽसि ऋषिप्रभावात् अन्तकोऽपि मयि प्रहर्तुं न प्रभुः न समर्थः। अन्ये हिंस्राः घातुकाः शरारुर्घातुको हिंस्रः इत्यमरः नमि कम्पि इत्यादिना रप्रत्ययः किमुत सुष्ठु न प्रभव इति योज्यम् बलवत् सुष्ठु किमुत स्वत्यतीव च निर्भरे इत्यमरः। भक्त्या गुरौ मय्यनुकम्पया च प्रीतास्मिते पुत्रवरं वृणीष्व न केवलानां पयसां प्रसूतिम् अवेहि मां कामदुघां प्रसन्नां। भक्त्येति हे पुत्र गुरौ भक्त्या मयि अनुकम्पया च ते तुभ्यं प्रीतास्मि क्रियाग्रहणमपि कर्तव्यमिति चतुर्थी वरं देवेभ्यो वरणीयमर्थं देवाद् वृते वरः श्रेष्ठे तिषु क्लीबं मनाक्प्रिये इत्यमरः। ऋणीष्व स्वीकुरु तथा हि मां केवलानां पयसां प्रसूतिं कारणं नावेहि न विद्धि किन्तु प्रसन्नां मां कामान् दोग्धीति कामदुखा दुह कब्घश्च इति कप्रत्ययः ताम् अवेहि विद्धि। ततः समानीयसमानितार्थी हस्तौ स्वहस्तार्जितवीरशब्दः वंशस्य कर्तारमनन्तकीर्तिं सुदक्षिणायां तनयं ययाचे। तत इति मानितार्थी स्वहस्तार्जितो वीर इति शब्दो येन सह एतेन दातृत्वं दैन्यराहित्यं च उक्तं स राजा हस्तौ समानीय संधाय अञ्जलिं बद्ध्वा इत्यर्थः। वंशस्य कर्तारं प्रवर्तयितारं अतएव रघुकुलमिति प्रसिद्धं अनन्तकीर्तिं स्थिरयशसं तनयं सुदक्षिणायां ययाचे। संतानकामाय तथेति कामं राज्ञे प्रतिश्रुत्य पयस्विनी सा दुग्ध्वा पयःपत्रपुटे मदीयं पुत्रोपभुङ्क्ष्वेति तमादिदेश। संतानेति सा पयस्विनी गौः संतानं कामयते इति संतानकामः कर्मण्यण् तस्मै राज्ञे तथेति काम्यते इति कामो वरः कर्मार्थे घञ् प्रत्ययः तं प्रतिश्रुत्य प्रतिज्ञाय हे पुत्र मदीयं पयः पत्रपुटे पत्रनिर्मितपात्रे दुग्ध्वा उपभुञ्च्व पिब इति तं नृपम् आदिदेश आज्ञापितवती।
वत्सस्य होमार्थविधेश्च शेषम् ऋषेरनुज्ञामधिगम्यमातः ऊधस्य मिच्छामि तवोपभोक्तुम् षष्ठांशमुर्व्या इव रक्षितायाः। वत्सस्येति हे मातः वत्सस्य वत्सपीतस्य शेषं वत्सपीतावशिष्टमित्यर्थः। होम एवार्धस्तस्य विधिरनुष्ठानं तस्य च शेषं हुतावशिष्टमित्यर्थः। तव ऊधसि भवं ऊधस्यं क्षीरं शरीरावयवाच्च इति यत्प्रत्ययः। रक्षितायाः उर्व्याः वसुधायाः वसुधोर्वी वसुंधरा इत्यमरः। षष्ठांशं षष्ठभागमिव ऋषेरनुज्ञाम् अधिगम्य उपगम्य उपभोक्तुमिच्छामि। इत्थं क्षितीशेन वसिष्ठधेनुः विज्ञापिता प्रीततरा बभूव तदन्विता हैमवता च कुक्षेः प्रत्याययौ आश्रममश्रमेण। इत्थमिति इत्थं क्षितीशेन दिलीपेन विज्ञापिता वसिष्ठस्य धेनुर्नन्दिनी प्रीततरा पूर्वं शुश्रूषया प्रीता सम्प्रत्यनया विज्ञापनया प्रीततरा अतिसन्तुष्टा बभूव तदन्विता तेन दिलीपेन युक्ता हैमवतात् हिमवत्सम्बन्धिनः कुक्षेः गुहायाः सकाशात् अश्रमेण अनायासेन आश्रमं प्रत्याययौ आगता च। तस्याः प्रसन्नेन्दुमुखः प्रसादम् गुरुर्नृपाणां गुरवे निवेद्य प्रहर्षचिह्नानुमितं प्रियायै शशंस वाचा पुनरुक्त एव। तस्या इति प्रसन्नेन्दुरिव मुखं यस्य सः नृपाणां गुरुः दिलीपः प्रहर्षचिह्नैः मुखरागादिभिः अनुमितमभ्यूहितं तस्याः धेनोः प्रसादम् अनुग्रहं प्रहर्षचिह्नैरेव ज्ञातत्वात् पुनरुक्त एव वाचा गुरवे निवेद्य विज्ञाप्य पश्चात् प्रियायै शशंस कथितवान्। कथितस्यैव कथनं पुनरुक्तिः न चेह तदस्ति किन्तु चिह्नैः कथितप्रायत्वात् पुनरुक्तया इव स्थितया इत्युत्प्रेक्षा। स नन्दिनीस्तन्यमनिन्दितात्मा सद्वत्सलो वत्सहुतावशेषम् पपौ वसिष्ठेन कृताभ्यनुज्ञः शुभ्रं यशो मूर्तमिवातितृष्णः। स इति अनिन्दितात्मा अगर्हितस्वभावः सत्सु वत्सलः प्रेमवान् सद्वत्सलः वत्सांसाभ्यां कामबल इति लच्प्रत्ययः। स दिलीपः वसिष्ठेन कृताभ्यनुज्ञः कृतानुमतिः सन् वत्सस्य हुतस्य च अवशेषं पीतहुतावशिष्टं नन्दिन्याः स्तन्यं क्षीरं शुभ्रं मूर्तं परिच्छिन्नं यश इव अतितृष्णः सन् पपौ। प्रातर्यथोक्तव्रतपारणान्ते प्रास्थानिकं स्वस्त्ययनं प्रयुज्य तौ दम्पती स्वां प्रति राजधानीं प्रस्थापयामास वशी वसिष्ठः। प्रातरिति वशी जितेन्द्रियः वसिष्ठः प्रातः यथोक्तस्य पूर्वोक्तस्य व्रतस्य गोसेवारूपस्य
अंगभूता या पारणा तस्या अन्ते प्रास्थानिकं प्रस्थानकाले भवं तत्कालोचितमित्यर्थः कालात् ठञ् इति ठञ् प्रत्ययः यथा कथञ्चित् गुणवृत्त्या काले वर्तमानत्वात् प्रत्यय इष्यते इति वृत्तिकारोक्तिः ईयते प्राप्यते अनेन इति अयनम् स्वस्त्ययनम् शुभावहम् आशीर्वादम् प्रयुज्य तौ दंपती सुदक्षिणा दिलीपौ स्वाम् राजधानीं प्रति प्रस्थापयामास प्रदक्षिणीकृत्य हुतं हुताशम् अनन्तरं भर्तुररुन्धतीं च धेनुं सवत्सां च नृपः प्रतस्थे सन्मङ्गलोदग्रतरप्रभावः प्रदक्षिणीकृत्येति नृपः हुतं हविषा प्रज्वलितं हुतमश्नातीति हुताशः अग्निः तं कर्मण्यण् भर्तुः मुनेः अनन्तरं प्रदक्षिणानन्तरम् इत्यर्थः अरुन्धतीं च सवत्सां धेनुञ्च प्रदक्षिणीकृत्य प्रगतो दक्षिणं प्रदक्षिणं तिष्ठद्गुप्रभृतीनि च इति अव्ययीभावः ततः च्विप्रत्ययः अप्रदक्षिणं प्रदक्षिणं सम्पद्यमानं कृत्वा प्रदक्षिणीकृत्य सद्भिः मङ्गलैः प्रदक्षिणादिभिः मङ्गलाचरणैः उदग्रतरप्रभावस्सन् प्रतस्थे श्रोत्राभिरामध्वनिना रथेन सधर्मपत्नी सहितः सहिष्णुः ययौ अनुद्घातसुखेन मार्गं स्वेनेव पूर्णेन मनोरथेन श्रोत्राभिरामेति धर्मपत्नी सहितः सहिष्णुः व्रतादिदुःखसहनशीलः स नृपः श्रोत्राभिरामध्वनिना श्रवणोत्सवस्वनेन अनुद्घातेन पाषाणाद्यप्रतिहतेन सुखः सुखकरः तेन रथेन स्वेन पूर्णेन सफलेन मनोरथेनेव मार्गमध्वानं ययौ मनोरथपक्षे ध्वनिः श्रुतिः अनुद्घातः प्रतिबन्धनिवृत्तिः तमाहितौत्सुक्यमदर्शनेन प्रजाः प्रजार्थव्रतकर्षिताङ्गम् नेत्रैः पपुः तृप्तिमनाप्नुवद्भिः नवोदयं नाथमिवौषधीनाम् तमिति अदर्शनेन प्रवासनिमित्तेन आहितौत्सुक्यं जनितदर्शनोत्कण्ठं प्रजार्थेन सन्तानार्थेन व्रतेन नियमेन कर्षितम् अङ्गं यस्य तं नवोदयं नवाभ्युदयं तं दिलीपं प्रजाः तृप्तिम् अनाप्नुवद्भिः अतिगृध्नुभिः नेत्रैः ओषधीनां नाथं चन्द्रमिव पपुः अत्याशया ददृशुः इत्यर्थः चन्द्रपक्षे अदर्शनं कलाक्षयनिमित्तं प्रजार्थं लोकहितार्थं व्रतं देवताभ्यः कलादाननियमः तञ्च सोमं पपुर्देवाः पर्यायेणानुपूर्वशः इति व्यासः उदयम् आविर्भावः अन्यत् समानम् पुरन्दरश्रीः पुरमुत्पताकम् प्रविश्य पौरैरभिनन्द्यमानः भुजे भुजङ्गेन्द्रसमानसारे भूयः स भूमेः धुरमाससञ्ज पुरन्दरेति पुरं पुरीमसुराणां धारयतीति पुरन्दरः शक्रः पुरुहूतः पुरन्दरः इत्यमरः पूसर्वयोर्दारिसहोरिति खच् वाचं यम
पुरंदरौ च इति मुमागमो निपातितः तस्य श्रीरिव श्रीर्यस्य स नृपः पौरैः अभिनन्द्यमानः उत्पताकमुच्छ्रितध्वजम् पताका वैजयन्ती स्यात् केतनं ध्वजमस्त्रियाम् इत्यमरः पुरं प्रविश्य भुजङ्गेन्द्रेण समानसारे तुल्यबले सारो बले स्थिरांशे च न्याये क्लीबं वरे त्रिषु इत्यमरः भुजे भूयः भूमेः धुरम् आससंज स्थापितवान्। अथ नयन समुत्थम् ज्योतिरत्रेरिवद्यौः सुरसरिदिवतेजो वह्निनिष्ठ्यूतमैशम् नरपतिकुलभूत्यै गर्भमाधत्तराज्ञी गुरुभिरभिनिविष्टम् लोकपालानुभावैः। अथेति अथ द्यौः सुरवर्त्म द्यौः स्वर्गसुरवत्मनोः इति विश्वः अत्रेर्महर्षेर्नयनाभ्याम् समुत्थम् उत्पन्नम् आतश्चोपसर्गे इति कप्रत्ययः तज्ज्योतिरिव चन्द्रमिव ऋक्षेशः स्यात् अत्रिनेत्रप्रसूतः इति हलायुधः। चन्द्रस्य अत्रिनेत्रोद्भूतत्वम् उक्तम् हरिवंशे नेत्राभ्याम् वारिशुस्राव दशधा द्योतयत् दिशः तम् गर्भम् दशधा पृष्टा दिशो देव्यो दधुस्ततः इत्यादिकम् तत्र द्रष्टव्यम्। सुरसरित् गंगा वह्निना निश्च्यूतम् क्षिप्तम् नुत्तनुन्नास्तनिश्यूत विद्धक्षिप्तेरिताः समाः इत्यमरः। ऐशम् तेजः स्कन्दमिव अत्र रामायणम् ते गत्वा पर्वतम् राम कैलासम् धातुमण्डितम् अग्निम् नियोजयामासुः पुत्रार्थम् सर्वदेवताः देवकार्यमिदम् देव समाधत्स्व हुताशन शैलपुत्र्याम् महातेजो गङ्गायाम् तेज उत्सृज देवतानाम् प्रतिज्ञाय गङ्गामभ्येत्य पावकः गर्भम् धारय वै देवि देवतानामिदम् प्रियम् इत्येतद्वचनम् श्रुत्वा दिव्यम् रूपमधारयत् स तस्या महिमाम् दृष्ट्वा समन्तादवशीर्यत समन्ततस्तु तान् देवीम् अभ्यषिञ्चत पावकः सर्वस्रोतांसि पूर्णानि गङ्गाया रघुनन्दना इत्यादि। राज्ञी सुदक्षिणा नरपतेर्दिलीपस्य कुलभूत्यै सन्ततिलक्षणायै गुरुभिः महद्भिः लोकपालानाम् अनुभावैः तेजोभिः अभिनिविष्टम् अनुप्रविष्टम् गर्भम् आधत्त दधौ इत्यर्थः। अत्र मनुः अष्टानाम् लोकपालानाम् वपुर्धारयते नृपः इति। अत्र आधत्त इत्यनेन स्त्रीकर्तृकधारणमात्रमुच्यते। मालिनीवृत्तमेतद् ननमयय युतेयम् मालिनी भोगि लोकैः इति लक्षणात् इति महामहोपाध्याय कोलाचलमल्लिनाथसूरिविरचितया सञ्जीवनी समाख्यया व्याख्यया समेतो महाकविश्रीकालिदासकृतौ रघुवंशे महाकाव्ये नन्दिनीवरप्रदानो नाम द्वितीयः सर्गः।